श्रियपतिगुं हवामहे निधीनान्ता निधिपतिगुं हवामहे वसोमम् अहमजानि गर्भधनाथमजासि गर्भधं मायम्बे अम्बालिके नमानयति गजनायत सर्वकाशवयगा कान्तीलवासिनीं मायं भूर्भुवः श्रीमन्महागणाधिपतये नमः। चढ़ा देंगे। लंबोदराय वक्रतुंडाय धूम्रकर्णाय नमो नमः। थोड़ा चावल, पुष्प और सुपारी देते हुए संकल्प करेंगे हवन के। जोडी माता एक एक सब। संकल्प। ले प्रेम सखा दे, ले ली अपनी, ले ले अपनी, ले ले। हाथ में चावल, पुष्प, सुपारी, कुछ दक्षिणा, जल लेते हुए संकल्प करेंगे। एक प्लेट दी। मड़ी से नू ले। सभी के हाथ में चावल, पुष्प, अक्षत, जल, दक्षिणा लेते हुए संकल्प करेंगे भगवान। जागा मोली फेंक देना महाराज। ॐ जुवा सुवासा परमीतागत सन्निभवति जायमानः तद्धीरासः कर्णन्ति स्वाध्यो मनसा देवयन्तः। वस्त्र उपवस्त्रं समर्पयामि। साम्ब सदाशिवाय नमः। सप्रुराय सवहनाय सशक्तिकाय नमो नमः। स्वाहा। ॐ धृतं धृतपावनः पिबत वधं वधपावनं पिबतान्तरिष हविरसि स्वाहा। दिशः प्रदिश दिशो विदधे दिशुतिभ्यः स्वाहा। ॐ जावाकुसा मधुमत्याश्विना सुनीतावती जथाजितं विशतं स्वाहा। ॐ भातोत्पदे पदिनादि हसनो मननमिवा भुवनस्ते महीतम् तनुसन्नो भवति पदे चतुपदे स्वाहा। ॐ जमाय तं विरसुते पुत्रमते स्वाहा। घर्माय स्वाहा। घर्म पितरे स्वाहा। ॐ देवताभ्यो पितृभ्यश्च महायोगिभ्यो च नमः स्वाहा। स्वधा नित्यमेव नमो नमः स्वधा। ॐ राजामि भ्रमरा बन्दमान सहस्रे यजमानो हविर्भिः हेरमानो वरुणेह मोदं स्वगुं समानयायुः प्रमभिः हं पदे वरुणाय स्वाहा। थोड़े जल के छींटे गिरा देंगे। थोड़ा हाथ में जल लेकर के न्यास करेंगे। थोड़ा अपने हाथ में, प्रधान जी, आप जल लीजिए। ओम नमस्ते तस्य गायत्री छंद याता। त्राणामनुष्टुं छन्द अभ्योचति त्राणां पक्ति छन्द नमस्ते अस्तु नीलग्रीवायति सप्तानां नुष्टुं छन्दः मानो महान्तिमिति तयो उत्सत ऋषि जगति छन्द सर्वेषामेको रुद्रो देवता न्यासे हवने च विनियोगः। छोड़ देंगे। चलिए। ओम नमः रुद्रमन्यमुतोऽपि कवे नमः वाभयमुतते नमः स्वाहा। ओम जाते घोरापापदासनस्य सत्वासतमयागि सन्ताभिचागते स्वाहा। जानहिंगे सन्तते विवरे कगुर्मायगंसि पुरुखण्डपृथिवीनवतसाताङ्गिरिसाक्षावदामति स्वाहा। परिमोच देवता प्रथमो दैवो भीकगणित सर्वांति भेद सर्वास्य धान्य धराति पराशिव स्वाहा। अशोचा संतोरो हिंगल जय चल गुरु नर्तो तुझी सुधा आगुरु गागो भगदी मह स्वाहा। अशोचो सति लगे विलो हितौ नंदो बाल समित संदाग सदो जाति नः स्वाहा। नमः नीलग्रास ध्यान वदिगंत कर्मवर्त नमः स्वाहा। फल भद्रातो जामल जगव भव प्राता भगवत स्वाहा। दैत्यन्तनो कपिलो विशिल्य बालवावतान सन्निजय भया पुरसन गंगति स्वाहा। जाते स्मृतमते उगते धनोतन परिविजय स्वाहा। फलते धनो गुरु तपसुदाते देवी भया पुण्यते तम्म स्वाहा। अवत धनो जगम सदेव सदे सदानाम काजीवन सुमनाव स्वाहा। नमः धगवान देवावत धर्ममे स्वाहा। मानव महन्तमुतमान स्वाहा। मानसौकेतने मानव गोमानस्य गुरिकामानवीरानुर्भाङ्गुत्र स्वाहा। नमो हिरण्यवाय सेनान्य धनपते नमो नमः सतिजय पतीनापते नमो नमः स्वाहा। ओम नमो नृत्य हरिकेशरी भूषणापते नमः स्वाहा। ओम नमो सच्चिजय भगीमते पतीनापते नमो नमः स्वाहा। ओम नमो हरिकेशाय भूषणापते नमो नमः स्वाहा। ओम नमो पुरुषाय विद्या ओम चित्रावसो सुतीते पारमसिय स्वाहा। ओम अग्निन्दुतं पुरोदत्य विवाहनं उपवरे देवाय सारयाभ्य स्वाहा। ओम आपोहितामयो भुवसानुर्जेत भातनो महेरणाय जगत स्वाहा। योनापृथवीनो भवान् शरानि सनिजान सर्वसम्प्रदाय स्वाहा। ओम तद्विजो परमं पदं सदा भ्रन्ति सूरयः धीरीं चतुरातम् स्वाहा। ओम पुरयेतु सोम देवसेनानामो भवञ्जते जयन्ति नाम मरुतो जन्तु ब्रह्म स्वाहा। आदित्यराजमात्रे आदिगुणं मुखाय धर्माय पिताय स्वाहा। ओम प्रजापतेन तुदिनान्यो विसारुपाणि परिता बभूव जगदामासे जीवमन्नो समुसं पितावद पिता वयगुं समाय मतेरयाम प्रजापते स्वाहा। नमः सर्वेभ्यो देवे पृथिवीमनुजेन्द्रजे दिवसिद्धा सर्वेभ्यो नमः स्वाहा। ओम ब्रह्मादिज्ञानं प्रथमं पुनसादिसेवितः गुरुभ्यो येन याव संसन्यासमासपिताः सत्यजोनिं सत्यदिवां ब्रह्मणे स्वाहा। अकराणां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो ममया हमजानिर्पदमातमजानिर्पदं स्वाहा। अम्बे अम्बिके अम्बालिके नमान्यतिकजन सत्यसव घर में नहीं छोड़ेंगे और अभी थोड़ी थोड़ी सामग्री निकालेंगे, थोड़ी थोड़ी मात्रा। थोड़ी थोड़ी सामग्री डालेंगे। हरि अम्मा गणानां गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो ममया हमजानि गर्भधमातमजासि गर्भधम् ॐ गणपते स्वाहा। ॐ अम्बे अम्बिके अम्बालिके नमानयति गजना शतसवकः सुवरेकाङ्कापीलवासिनीं स्वाहा। तत्त्वाजामि प्रमला वन्दमान ददादाते जजमानो हविर्भिः यजमानो वरुणे हवोदर्शं समानयायु प्रमुखे स्वाहा। गङ्गे च जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले यस्मिन् सन्निधं कुरु स्वाहा। अयोध्या मथुरा माया काशी काञ्ची अवन्तिका पुरी द्वारावती चैव सप्तैता सिद्धि दायकः स्वाहा। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः स्वाहा। ओमागिरेण रजसावतमानो निवेशयन् मतन्मतञ्च हिरमेण सवितारथेनो देवो जातिफलानि भजन् स्वाहा। ॐ इमं देवा हृदगुं घोरं महते क्षत्राय महते चैताय महते रानराजाय चन्द्राय इममुषे मुत्रमुषे पुत्रमुषे विषये खगो मे राजा गोमागं ब्रह्मणानागं राजा स्वाहा। अग्निमुधान्तिवः कुकुस्पतिः पृथिव्या अयं यपगुं श्रीचिन्वरे स्वाहा। उदमुद स्वाग्ने प्रतिजाग्रही त्वमिषा पूर्ते सगुं सृजेतामयं च अस्मिन् न दस्ते यद्युत्तरविषे देवा यजमान च सीदत स्वाहा। बृहस्पति अदिति जगोधनमुदवैतमुजम्नेषु यजवासं ऋतप्रजातं तस्मासुतविडं देहि चित्रं स्वाहा। अनास्परित्रो रथं रमणादेवीपदत्रम्बय सोमं प्रजापति ऋतेन सतेन्द्राय विपानगुं सुगमन्दतन्द्रन्दृश्यमिदं पयोमृतं मधु स्वाहा। सन्नो देवीरभिजयापो भवन्तु पीतये सञ्जोर्भुवन्तु नः स्वाहा। सहस्राभूतिः सदावृतः सकाले सृजयावृता स्वाहा। ॐ केतुः किरवन्नकेतवेऽपि सोमर्याय वसते समुदति जायथा स्वाहा। त्र्यम्बकं जजामहे सुगन्धिं पुटिवसनम् उर्वारुकं वन्दन मृतर्मुषीयमानचात स्वाहा। श्रीजते श्रीजपन्यापहोरात्रे पार्श्वेन सुनादिरूपमशिरो व्यर्थं मयिघाणामं मयिघाण सर्वलोकं मयिघाण स्वाहा। ॐ यदगन्धं ब्रह्मं जायमानौदं समुद्रात् दुदं वा पुरिशदशे तेन जपचारशवाउपसोऽयं मयि जातं ते वरुण स्वाहा। ॐ विशोररागमशिरो सुत्रैतो विशोशिरो ध्रुवशिरो स्वाहा स्वाहा। ॐ आत्मान श्यामलो ब्रह्मवचसि जायतामाराज्ये राज्यन्न सूराय सत्योदीक्षाधि महारथो जायतां दुधे धनु ऊढ ऊढागडावाणासु सप्ति पुनर्दुषादिषु रथैता धवयो युगा यजमानवीरो जायतां निकामे निकामेन पर्जन्नु वलतु भजो नो कदयः प्रचन्तां योगक्षेमो नः कलतां स्वाहा। ॐ सजो सजोषा इन्द्रसवरो मरुभि सोमं दिवसि बृहत्यासुरविद्वान् जयशत्रुगुम् अवमान्वतरमुक्षीय तरङ्गरमणीय जटाकलापं गौरी निरन्तरविभूषितमामभागं नारायणव्यमदङ्गमदापहारं वाराणसीपुरपते भज विश्वनाथं वाराणसीपुरपते भज विश्वनाथम्। चलिए, अब प्रारंभ करेंगे। महामृत्युंजय मंत्र से हम आहुतियां छोड़ेंगे। बोल के, थोड़ा बोल के। हाँ, तैयार सभी लोग हो जाएंगे। एक भी आहुति छोड़ेंगे नहीं। ये भगवान के मूल मंत्र का आहुति है। एक भी आहुति छूटे ना। आराम आराम से स्वाहा शब्द के साथ आहुति छोड़ेंगे। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धन मृतर्मुक्षीयमामृतात् स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृतर्मुक्षीय मामृतात् स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृतर्मुक्षीय मामृतात् स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृतर्मुक्षीय मामृतात् स्वाहा। त्वं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृतर्मुक्षीय मामृतात् स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृतर्मुक्षीय मामृतात् स्वाहा। त्वं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृतर्मुक्षीय मामृतात् स्वाहा। त्र्यम्बकं यजामहे स्वाहा। ओम नमो सुतांते ज्ञानानां पते नमो नमः स्वाहा। ओम रोहिताय पते विशालां पते नमो नमः स्वाहा। ओम नमो सहस्रां पते नमो नमः स्वाहा। ओम नमः भवाय च नमः भवाय च नमः शङ्कराय च शङ्कराय च नमः शिवाय च शिवतराय च नमः स्वाहा। ओम नमो हिरण्यवाहाय सेनापते नमो नमः प्रसिद्ध हरिके शंभराय शंभुराय नमः शंकराय वज्राय च नमः स्वाहा। एक बार जल के छींटे लगा देंगे। સારી લેજો. वन्दनात्मजगन्मतीयमामृतात् स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान्मृतर्मुक्षीयमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान्मृतर्मुक्षीयमामृतात् स्वाहा। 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 त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृतर्मुक्षीयमामृतात् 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 स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृतर्मुक्षीयमामृतात् स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृतर्मुक्षीयमामृतात् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृतर्मुक्षीयमामृतात् स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं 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 पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृतर्मुक्षीयमामृतात्। स्वाहा। त्र्यंबकं यजामहे सुगन्धिं तुलसीवर्धनम् उर्वारुकमिव वन्दनान् पुत्रमुक्षीयमामृतात् स्वाहा। त्र्यंबकं यजामहे सुगन्धिं तुलसीवर्धनम् उर्वारुकमिव वन्दनान् मृत्युञ्जयामृतात् स्वाहा। त्र्यंबकं यजामहे सुगन्धिं तुलसीवर्धनम् उर्वारुकमिव वन्दनान् पुत्रमुक्षीयमामृतात् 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 स्वाहा।